श्रीमद्देवी भागवतान्तर्गत मणिद्वीपवर्णनम्। अथ श्रीमद्देवी भागवते द्वादशस्कन्धे द्वादशोऽध्यायः। व्यास उवाच तदेव देवी सदनं मध्यभागे विराजते, सहस्रस्तम्भसंयुक्ताश्चत्वारस्तेषु मण्डपाः, शृङ्गारमण्डपश्चैको मुक्तिमण्डप एव च, ज्ञानमण्डपसंज्ञस्तु तृतीयः परिकीर्तितः, एकान्तमण्डपश्चैव चतुर्थः परिकीर्तितः, नानावितानसंयुक्ता नानाधूपैस्तु धूपिताः, कोटिसूर्यसमाः कान्त्या भ्राजन्ते मण्डपाः शुभाः, तन्मण्डपानां परितः काश्मीरवनिका स्मृता, मल्लिका कुन्दवनिका यत्र पुष्कलकाः स्थिताः, असङ्ख्याता मृगमदैः पूरितास्तत्स्रवा नृपा, महापद्माटवी तद्वद्रत्नसोपाननिर्मिता, सुधारसेन सम्पूर्णा गुञ्जन्मत्तमधुव्रता, हंसकारण्डवाकीर्णा गन्धपूरितदिक्तटा, वनिकानां सुगन्धैस्तु मणिद्वीपं सुवासितम्, शृङ्गारमण्डपे देव्यो गायन्ति विविधैः स्वरैः, सभासदो देववरा मध्ये श्रीजगदम्बिका, मुक्तिमण्डपमध्ये तु मोचयत्यनिशं शिवा, ज्ञानोपदेशं कुरुते तृतीये नृपमण्डपे, चतुर्थमण्डपे चैव जगद्रक्षा विचिन्तनं, मन्त्रिणी सहिता नित्यं करोति जगदम्बिका, चिन्तामणिगृहे राजन् शक्तितत्त्वात्मकैः परैः, सोपानैर्दशभिर्युक्तो मञ्चकोऽप्यधिराजते, ब्रह्मा विष्णुश्च रुद्रश्च ईश्वरश्च सदाशिवः, एते मञ्चखुराः प्रोक्ता फलकस्तु सदाशिवः, तस्योपरि महादेवो भुवनेशो विराजते, या देवी निजलीलार्थं द्विधा भूता बभूवः, सृष्ट्यादौ तु स एवायां तदर्धाङ्गो महेश्वरः, कन्दर्पदर्पनाशोद्यत्कोटिकन्दर्पसुन्दरः, पञ्चवक्त्रस्त्रिनेत्रश्च मणिभूषणभूषितः, हरिणाभीतिपरशून् वरं च निजबाहुभिः, दधानः षोडशाब्दोऽसौ देवः सर्वेश्वरो महान्, कोटिसूर्यप्रतीकाशश्चन्द्रकोटिसुशीतलः, शुद्धस्फटिकसङ्काशस्त्रिनेत्रः शीतलद्युतिः, वामाङ्के सन्निषण्णास्य देवी श्रीभुवनेश्वरी, नवरत्नगणाकीर्णकाञ्चीदाम विराजिता, तप्तकाञ्चनसन्नद्धवैदूर्याङ्गदभूषणा, कनच्छ्रीचक्रताटङ्कविटङ्कवदनाम्बुजा, ललाटकान्तिविभवविजितार्धसुधाकरा, बिम्बकान्तितिरस्कारिरदच्छदविराजिता, लसत्कुङ्कुमकस्तूरीतिलकोद्भासितानना, दिव्यचूडामणिस्फारचञ्चच्चन्द्रकसूर्यका, उद्यत्कविसमस्वच्छनासाभरणभासुरा, चिन्ताकलम्बितस्वच्छमुक्ता गुच्छविराजिता, पाटीरपङ्ककर्पूरकुङ्कुमालङ्कृतस्तनी, विचित्रविविधाकल्पा कम्बुसङ्काशकन्धरा, दाडिमीफलबीजाभदन्तपङ्क्तिविराजिता, अनर्घ्यरत्नघटितमुकुटाञ्चितमस्तका, मत्तालिमाला विलसदलकाढ्यमुखाम्बुजा, कळङ्ककार्ष्यनिर्मुक्तशरच्चन्द्रनिभानना, जाह्नवी सलिलावर्तशोभिनाभिविभूषिता, माणिक्यशकलाबद्धमुद्रिकाङ्गुलिभूषिता, पुण्डरीकदलाकारनयनत्रयसुन्दरी, कल्पिताच्छमहारागपद्मरागोज्ज्वलप्रभा, रत्नकिङ्किणिकायुक्तरत्नकङ्कणशोभिता, मणिमुक्ता सरापारलसत्पदकसन्ततिः, रत्नाङ्गुलिप्रविततप्रभा जाललसत्करा,
कञ्चुकी गुम्फितापारनानारत्नततिद्युतिः मल्लिका मोदिधम्मिल्लमल्लिकालिसरावृता सुवृत्तनिबिडोत्तुङ्गकुचभारलसा शिवा वरपाशाङ्कुशाभीतिलसद्बाहुचतुष्टया सर्वशृङ्गारवेषाढ्या सुकुमाराङ्गवल्लरी सौन्दर्यधारा सर्वस्वा निर्व्याजकरुणामयी निजसंलापमाधुर्यविनिर्भत्सितकच्छपी कोटिकोटिरवीन्दूनां कान्तिं या बिभ्रती परा नानासखीभिर्दासीभिस्तथा देवाङ्गनादिभिः सर्वाभिर्देवताभिस्तु समन्तात् परिवेष्टिता इच्छाशक्त्या ज्ञानशक्त्या क्रियाशक्त्या समन्विता लज्जातुष्टिस्तथा पुष्टिः कीर्तिः कान्तिः क्षमा दया बुद्धिर्मेधा स्मृतिर्लक्ष्मीर्मूर्तिमत्योऽङ्गना स्मृताः जया च विजया चैवाप्यजिता चापराजिता नित्या विलासिनी दोग्ध्री त्वघोरा मङ्गला नवा पीठशक्तय एतास्तु सेवन्ते यां पराम्बिकाम् यस्यास्तु पार्श्वभागे स्तो निधीतौ शङ्खपद्मकौ नवरत्नवहा नद्यस्तथा वै काञ्चनस्रवाः सप्तधातुवहा नद्यो निधिभ्यां तु विनिर्गताः सुधा सिन्ध्वन्तगामिन्यस्ताः सर्वा नृपसत्तमा सा देवी भुवनेशानि तद्वामाङ्के विराजते सर्वेशत्वं महेशस्य यत्सङ्गादेव नान्यथा चिन्तामणिगृहस्यास्य प्रमाणं शृणु भूमिपा सहस्रयोजनायामं महान्तस्तत्प्रचक्ष्यते तदुत्तरे महाशालाः पूर्वस्माद्विगुणाः स्मृताः अन्तरिक्षगतं त्वेतन्निराधारं विराजते सङ्कोचश्च विकासश्च जायतेऽस्य निरन्तरम् पटवत्कार्यवशतः प्रलये सर्जने तथा शालानां चैव सर्वेषां सर्वकान्तिपरावधि चिन्तामणिगृहं प्रोक्तं यत्र देवी महोमयी ये ये उपासकाः सन्ति प्रतिब्रह्माण्डवर्तिनः देवेषु नागलोकेषु मनुष्येष्वितरेषु च श्रीदेव्यास्ते च सर्वेऽपि व्रजन्त्यत्रैव भूमिपा देवी क्षेत्रे ये त्यजन्ति प्राणान् देव्यर्चने रताः ते सर्वे यान्ति तत्रैव यत्र देवी महोत्सवा घृतकुल्या दुग्धकुल्या दधिकुल्या मधुस्रवाः स्यन्दन्ति सरितः सर्वास्तथा मृतवहाः पराः द्राक्षारसवहाः काश्चिज्जम्बूरसवहाः पराः आम्रेक्षुरसवाहिन्यो सद्यस्तास्तु सहस्रशः मनोरथफलावृक्षा वाप्यः कूपास्तथैव च यथेष्टपानफलदानन्यूनं किञ्चिदस्ति हि न रोगपलितं वापि जरा वापि कदाचन न चिन्ता न च मात्सर्यं कामक्रोधादिकं तथा सर्वे युवानस्तस्त्रीकाः सहस्रादित्यवक्षसः भजन्ति सततं देवीं तत्र श्रीभुवनेश्वरीं केचित् सलोकतापन्नाः केचित् सामीप्यतां गताः सरूपतां गताः केचित् साष्टितां च परे गताः यास्तु देवतास्तत्र प्रतिब्रह्माण्डवर्तिनां समष्टयस्थितास्तास्तु सेवन्ते जगदीश्वरीं सप्तकोटिमहामन्त्रा मूर्तिमन्त उपासते महाविद्याश्च सकलाः साम्यावस्थात्मिकां शिवां कारणब्रह्मरूपां तां मायाशबलविग्रहाम् इत्थं राजन्मया प्रोक्तं मणिद्वीपं महत्तरं न सूर्यचन्द्रौ नो विद्युत्कोटयोऽग्निस्तथैव च एतस्य भासा कोट्यंशेनापि ते समाः क्वचिद्विद्रुमसङ्काशं क्वचिन्मरकतच्छवी
विद्युद्भानुसमच्छायं मध्यसूर्यसमं क्वचित् विद्युत्कोटिमहाधारा सारकान्तिततं क्वचित् क्वचित् सिन्दूरनीलेन्द्रमाणिक्यसदृशच्छवी हीरसारमहागर्भद्धगद्धगितदिक्तटं कान्त्या दावानलसमं तप्तकाञ्चनसन्निभम् क्वचित् चन्द्रोपलोद्गारं सूर्योद्गारं च कुत्रचित् रत्नशृङ्गिसमायुक्तं रत्नप्राकारगोपुरं रत्नपत्रे रत्नफलैर्वृक्षैश्च परिमण्डितं नृत्यन्मयूरसङ्घैश्च कपोतरणितोज्ज्वलं कोकिलाकाकलीलापैः शुकलापैश्च शोभितम् सुरम्यरमणीयाम्बुलक्ष्यावधिसरोवृतं तन्मध्यभागविलसद्विकचद्रत्नपङ्कजैः सुगन्धिभिः समन्तात्तु वासितं शतयोजनं मन्दमारुतसम्भिन्नचलद्रुमसमाकुलं चिन्तामणिसमूहानां ज्योतिषावितताम्बरम् रत्नप्रभाभिरभितो धगद्धगितदिक्तटं वृक्षवातमहागन्धवातव्रातसुपूरितं धूपधूपायितं राजन्मणिदीपायुतोज्ज्वलं मणिजालकसच्छिद्रतरलोदरकान्तिभिः दिङ्मोहजनकं चैतद्दर्पणोदरसंयुतम् ऐश्वर्यस्य समग्रस्य शृङ्गारस्याखिलस्य च सर्वज्ञतायाः सर्वायास्तेजसश्चाखिलस्य च पराक्रमस्य सर्वस्य सर्वोत्तमगुणस्य च सकलाया दयायाश्च समाप्तिरिह भूपते राज्ञ आनन्दमारभ्य ब्रह्मलोकान्तभूमिषु आनन्दाये स्थिताः सर्वे तेऽत्रैवान्तर्भवन्ति हि इति ते वर्णितं राजन्मणिद्वीपं महत्तरम् महादेव्याः परं स्थानं सर्वलोकोत्तमोत्तमम् एतस्य स्मरणात् सद्यः सर्वं पापं विनश्यति प्राणोत्क्रमणसन्धौ तु स्मृत्वा तत्रैव गच्छति अध्यायपञ्चकं त्वेतत् पठेन्नित्यं समाहितः भूतप्रेतपिशाचादिबाधा तत्र भवेन्न हि नवीनगृहनिर्माणे वास्तुयागे तथैव च पठितव्यं प्रयत्नेन कल्याणं तेन जायते इति श्रीमद्देवी भागवते महापुराणे 12 स्कन्धे मणिद्वीपवर्णनं नाम 12 सर्वं श्रीमातृचरणारविन्दार्पणमस्तु। स्वस्ति।